శ్రీ సరస్వతి అష్టోత్తర ఓం సరస్వత్యై నమ మహాభద్రాయ నమ ఓం మహామాయాయ నమ ఓం వరప్రదాయ నమ ఓం శ్రీపాదాయ నమ ఓ పద్మనిలయాయ నమ పద్మాక్ష నమ ఓం పద్మవక్ాయ నమ ఓం శివానుజాయ నం పుస్తకహస్త జ్ఞానముద్రాయ నమ ॐ रमायै नमः ॐ कामरेपिण्ये नमः ॐ महाविद्यायै नमः ॐ महापातकनाशिन्यै नमः ॐ महाशयाय नमः ॐ मालिन्ये नमः ॐ महाभोगायै नमः ॐ महाभुजायै नमः ॐ महाभायै नमः ॐ महोत्सरायै नमः ॐ दिव्याङ्गाय नमः ॐ सुरवन्दितायै नमः ॐ महाकाल्यै नमः ॐ महापाशाय नमः ॐ महाकाराय नमः ॐ महाङ्कुशाय नमः ॐ पीताय नमः ॐ विमलाय नमः ॐ विश्वास्य नमः ॐ विद्मन्मलाय नमः वैष्णव्य नमः ॐ चन्द्रिकाय नमः ॐ चन्द्रलेखाविभूषिताय नमः ॐ महाफलाय नमः ॐ सावित्र्ये नमः ॐ सुरासुराय नमः ॐ देव्ये नमः ॐ दिव्यालङ्कारभूषिताय नमः ॐ वाग्देव्यै नमः वसुधाय नमः ॐ त्रिव्याय नमः ॐ महाभद्राय नमः ॐ भोगदाय नमः ॐ गोविन्दाय नमः ॐ भारत्ये नमः ॐ भामाय नमः ॐ गोमत्यै नमः ఓం జటిలాయ నమ వింధ్యవాసాయ ఓం చండికాయ నమ ఓం సుభద్రాయ నమ సురపూజిత ఓ వినిద్రాయ వైష్ణవ్యే నమ బ్రాహ్మే నమ బ్రహ్మజ్ఞానైకసాదన్య నమ సౌదాన్య నమ సుధామూర్త ఓం సువీన్యాయ నమ ॐ सुवासिन्यै नमः ॐ महाविद्याय नमः ॐ ब्रह्मचाय नमः ॐ विशालायै नमः ॐ पद्मलोचनाय नमः ॐ शुभांसुरप्रमर्दिनै नमः ॐ धूमलोचनमर्दनाय नमः ॐ सर्वात्मिकाय नमः ॐ त्रयीमूर्त्यै नमः ॐ शुभधाय नमः ॐ शास्त्ररूपिण्यै नमः ॐ सर्वदेवस्तुताय नमः ॐ सौम्यायै नमः ॐ सुरासुरनमस्कृताय नमः ॐ रक्तबीजनिमन्त्रय नमः ॐ चामुण्डायै नमः ॐ मुण्डकायै नमः ॐ अम्बिकायै नमः ॐ कालरात्रे नमः ॐ प्रहरणाय नमः ॐ कलाधारायै नमः ॐ निरञ्जनायै नमः ॐ दरारोहाय नमः ॐ वाग्देव्यै नमः ॐ वाग्ये नमः ॐ वारिजासनायै नमः ॐ चित्रदन्धाय नमः ॐ विभूषितायै नमः ॐ कान्ताय नमः ॐ कामप्रदाय नमः ॐ मध्याय नमः ॐ रूपसौभाग्यदायिन्यै नमः ॐ श्वेतवसनाय नमः ॐ रक्तमज्ञाय नमः ॐ द्विभुजाय नमः ॐ सुरपूजितायै नमः ॐ निरञ्जननीलजाय नमः ॐ चतुर्वर्गफलप्रदायै नमः ॐ चतुरारणसाम्राज्ञै नमः ॐ ब्रह्मविष्णुशिवात्मिकाय नमः ॐ हंसासनाय नमः ॐ महाविद्याय नमः ॐ मन्त्रविद्याय नमः ॐ सरस्वत्यै नमः ಓಂ ಮಹಾಸರಸ್ವತ್ಯೈ ನಮಃ ಓಂ ತಂತ್ರವಿ ನಮಃ ಓಂ ವೇದ ತತ್ಪರಾಯೈ ನಮಃ ಇ ಶ್ರೀ ಸರಸ್ವತಿ ಅಷ್ಟೋತ್ತರ ಸಂಪೂರ್ಣ ಸರ್ವೇ ಜನ ಸುಖಿನೋ ಭವಂತು